श्रीगणेशाय नमः। अथ श्री विनायक स्तोत्र। देवदेवसुतं देवं जगद्विघ्नविनायकं हस्तिरूपं महाकायं सूर्यकोटिसमप्रभं वामनं जटिलं कान्तं ह्रस्वग्रीवं महोदरं धूम्रसिन्दूरयुद्गण्डं विकटं प्रकटोत्कटम् एकदन्तं प्रलम्बोष्ठं नागयज्ञोपवीतिनं त्र्यक्षं गजमुखं कृष्णं सुकृतं रक्तवाससं दन्तपाणिं च वरदं ब्रह्मण्यं ब्रह्मचारिणं पुण्यं गणपतिं दिव्यं विघ्नराजं नमाम्यहं। देवं गणपतिं नाथं विश्वस्याग्रेतुगामिनं देवानामधिकं श्रेष्ठं नायकं सुविनायकं नमामि भगवं देवम् अद्भुतं गणनायकं। वक्रतुण्डप्रचण्डाय उग्रतुण्डाय ते नमः। चण्डाय गुरुचण्डाय चण्डचण्डाय ते नमः। मत्तोन्मत्तप्रमत्ताय नित्यमत्ताय ते नमः। उमासुतं नमस्यामि गङ्गापुत्राय ते नमः। ओङ्काराय वषट्कार स्वाहाकाराय ते नमः। मन्त्रमूर्ते महायोगिन् जातवेदे नमो नमः। परशुपाशकहस्ताय गजहस्ताय ते नमः। मेघाय मेघवर्णाय मेघेश्वर नमो नमः। घोराय घोररूपाय घोरघोराय ते नमः। पुराणपूर्वपूज्याय पुरुषाय नमो नमः। मदोत्कटनमस्तेस्तु नमस्ते चण्डविक्रम। विनायक नमस्तेस्तु नमस्ते भक्तवत्सल। भक्तप्रियाय शान्ताय महातेजस्विने नमः। यज्ञाय यज्ञहोत्रे च यज्ञेशाय नमो नमः। नमस्ते शुक्लभस्मांग शुक्लमालाधराय च मदक्लिन्नकपोलाय गणाधिपतये नमः। रक्तपुष्पप्रियाय च रक्तचन्दनभूषित अग्निहोत्राय शान्ताय अपराजयते नमः। आखुवाहनदेवेश एकदन्ताय ते नमः। शूर्पकर्णाय शूराय दीर्घदन्ताय ते नमः। विघ्नं हरतु देवेश शिवपुत्रो विनायकः। जपादस्यैव होमाच्च सन्ध्योपासनस्तथा विप्रो भवति वेदाढ्यः क्षत्रियो विजयी भवेत्। वैश्यो धनसमृद्धः स्यात् शूद्रः पापैः प्रमुच्यते। गर्भिणी जनयेत् पुत्रं कन्या भर्तारमाप्नुयात्। प्रवासी लभते स्थानं बद्धो बन्धात् प्रमुच्यते। इष्टसिद्धिमवाप्नोति पुनात्यासत्तमं कुलं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं सर्वकामप्रदं पुंसां पठतां शृणुतामपि। अथ श्री शनि स्तोत्र। कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः। नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन। तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा
वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैर्माशगुडान्नोदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिगयजुः साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। अथ श्री राहु स्तोत्रम्। शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजङ्गे शस्तीक्ष्णद्रङ्ष्ट्रः क्रूरकर्माग्रहाधिपः 12 नामानि नित्यं यो नियतः पठेत् जप्त्वा तु प्रतिमां रम्यां शीशजां माशसुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दूर्वाण्याज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावद् अष्टोत्तरं शतं हुत्वैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकं सर्वापदविनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिनवरदायक गरलातिगरालास्य गदान्मेनाशयाखिलान् स्वरभानो सर्पवदन सुधाकरविमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्नो जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरतिप्रसन्नः
अथ श्री केतु स्तोत्र। मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्र विशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमं। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमं। गुह्यात् गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ। नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुक्थ्यधान्ये विलिखित षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखित च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारी प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्री गणपति शनि राहु केतु देवार्पणमस्तु। अथ श्री विनायक स्तोत्र। देवदेवसुतं देवं जगद्विघ्नविनायकं हस्तिरूपं महाकायं सूर्यकोटिसमप्रभं वामनं जटिलं कान्तं ह्रस्वग्रीवं महोदरं धूम्रसिन्दूरयुद्गण्डं विकटं प्रकटोत्कटम् एकदन्तं प्रलम्बोष्ठं नागयज्ञोपवीतिनं त्र्यक्षं गजमुखं कृष्णं सुकृतं रक्तवाससं दन्तपाणिं च वरदं ब्रह्मण्यं ब्रह्मचारिणं पुण्यं गणपतिं दिव्यं विघ्नराजं नमाम्यहं। देवं गणपतिं नाथं विश्वस्याग्रेतुगामिनं देवानामधिकं श्रेष्ठं नायकं सुविनायकं नमामि भगवं देवम् अद्भुतं गणनायकं। वक्रतुण्डप्रचण्डाय उग्रतुण्डाय ते नमः। चण्डाय गुरुचण्डाय चण्डचण्डाय ते नमः। मत्तोन्मत्तप्रमत्ताय नित्यमत्ताय ते नमः। उमासुतं नमस्यामि गङ्गापुत्राय ते नमः। ओङ्काराय वषट्कार स्वाहाकाराय ते नमः। मन्त्रमूर्ते महायोगिन् जातवेदे नमो नमः। परशुपाशकहस्ताय गजहस्ताय ते नमः। मेघाय मेघवर्णाय मेघेश्वर नमो नमः। घोराय घोररूपाय घोरघोराय ते नमः।
पुराणपूर्वपूज्याय पुरुषाय नमो नमः। मदोत्कट नमस्तेस्तु नमस्ते चण्डविक्रम। विनायक नमस्तेस्तु नमस्ते भक्तवत्सल। भक्तप्रियाय शान्ताय महातेजस्विने नमः। यज्ञाय यज्ञहोत्रे च यज्ञेशाय नमो नमः। नमस्ते शुक्लभस्मांग शुक्लमालाधराय च मदक्लिन्नकपोलाय गणाधिपतये नमः। रक्तपुष्पप्रियाय च रक्तचन्दनभूषित अग्निहोत्राय शान्ताय अपराजयते नमः। आखुवाहन देवेश एकदन्ताय ते नमः। शूर्पकर्णाय शूराय दीर्घदन्ताय ते नमः। विघ्नं हरतु देवेश शिवपुत्रो विनायकः। जपादस्यैव होमाच्च सन्ध्योपासनस्तथा विप्रो भवति वेदाढ्यः क्षत्रियो विजयी भवेत्। वैश्यो धनसमृद्धः स्यात् शूद्रः पापैः प्रमुच्यते। गर्भिणी जनयेत् पुत्रं कन्या भर्तारमाप्नुयात्। प्रवासी लभते स्थानं बद्धो बन्धात् प्रमुच्यते। इष्टसिद्धिमवाप्नोति पुनात्यासत्तमं कुलं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं सर्वकामप्रदं पुंसां पठतां शृणुतामपि। अथ श्री शनि स्तोत्र। कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः। नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्। गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी। एकस्त्रिधारिगयजुः साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। अथ श्री राहु स्तोत्र। शृण्वन्तु मुनयः सर्वे
राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजङ्गे शस्तीक्ष्णद्रङ्ष्ट्रः क्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यं यो नियतः पठेत् जप्त्वा तु प्रतिमां रम्यां शीशजां माशसुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दूर्वाण्याज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावद् अष्टोत्तरं शतं हुत्वैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकं सर्वापदविनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिनवरदायक गरलातिगरालास्य गदान्मेनाशयाखिलान् स्वरभानो सर्पवदन सुधाकरविमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्नो जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरति प्रसन्नः। अथ श्री केतु स्तोत्र। मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमं। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमं गुह्यात् गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ। नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुक्थ्यधान्ये विलिखित षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखित च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारी प्रदापयेत्
दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्री गणपति शनि राहु केतु देवार्पणमस्तु। अथ श्री विनायक स्तोत्र। देवदेवसुतं देवं जगद्विघ्नविनायकं हस्तिरूपं महाकायं सूर्यकोटिसमप्रभं वामनं जटिलं कान्तं ह्रस्वग्रीवं महोदरं धूम्रसिन्दूरयुद्गण्डं विकटं प्रकटोत्कटम् एकदन्तं प्रलम्बोष्ठं नागयज्ञोपवीतिनं त्र्यक्षं गजमुखं कृष्णं सुकृतं रक्तवाससं दन्तपाणिं च वरदं ब्रह्मण्यं ब्रह्मचारिणं पुण्यं गणपतिं दिव्यं विघ्नराजं नमाम्यहं। देवं गणपतिं नाथं विश्वस्याग्रेतुगामिनं देवानामधिकं श्रेष्ठं नायकं सुविनायकं नमामि भगवं देवम् अद्भुतं गणनायकं। वक्रतुण्डप्रचण्डाय उग्रतुण्डाय ते नमः। चण्डाय गुरुचण्डाय चण्डचण्डाय ते नमः। मत्तोन्मत्तप्रमत्ताय नित्यमत्ताय ते नमः। उमासुतं नमस्यामि गङ्गापुत्राय ते नमः। ओङ्काराय वषट्कार स्वाहाकाराय ते नमः। मन्त्रमूर्ते महायोगिन् जातवेदे नमो नमः। परशुपाशकहस्ताय गजहस्ताय ते नमः। मेघाय मेघवर्णाय मेघेश्वर नमो नमः। घोराय घोररूपाय घोरघोराय ते नमः। पुराणपूर्वपूज्याय पुरुषाय नमो नमः। मदोत्कटनमस्तेस्तु नमस्ते चण्डविक्रम। विनायक नमस्तेस्तु नमस्ते भक्तवत्सल। भक्तप्रियाय शान्ताय महातेजस्विने नमः। यज्ञाय यज्ञहोत्रे च यज्ञेशाय नमो नमः। नमस्ते शुक्लभस्मांग शुक्लमालाधराय च मदक्लिन्नकपोलाय गणाधिपतये नमः। रक्तपुष्पप्रियाय च रक्तचन्दनभूषित अग्निहोत्राय शान्ताय अपराजयते नमः। आखुवाहन देवेश एकदन्ताय ते नमः। शूर्पकर्णाय शूराय दीर्घदन्ताय ते नमः। विघ्नं हरतु देवेश शिवपुत्रो विनायकः। जपादस्यैव होमाच्च सन्ध्योपासनस्तथा विप्रो भवति वेदाढ्यः क्षत्रियो विजयी भवेत्। वैश्यो धनसमृद्धः स्यात् शूद्रः पापैः प्रमुच्यते। गर्भिणी जनयेत् पुत्रं कन्या भर्तारमाप्नुयात्। प्रवासी लभते स्थानं बद्धो बन्धात् प्रमुच्यते। इष्टसिद्धिमवाप्नोति पुनात्यासत्तमं कुलं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं सर्वकामप्रदं पुंसां पठतां शृणुतामपि। अथ श्री शनि स्तोत्र। कोडोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः
नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुरः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैर्माशगुडान्नोदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिगयजुः साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। अथ श्री राहु स्तोत्रम्। शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजङ्गे षष्तीक्ष्णद्रङ्ष्ट्रः क्रूरकर्माग्रहाधिपः 12 नामानि नित्यं यो नियतः पठेत् जप्त्वा तु प्रतिमां रम्यां शीशजां माशसुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दूर्वाण्याज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावद् अष्टोत्तरं शतं हुत्वैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकं सर्वापदविनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिनवरदायक गरलातिगरालास्य गदान्मेनाशयाखिलान् स्वरभानो सर्पवदन सुधाकरविमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्नो जायते भीतिः महारोगस्य का कथा
सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः। आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरतिप्रसन्नाः। अथ श्री केतु स्तोत्र। मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्यात् गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति कुलुक्थ्यधान्ये विलिखित षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखित च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारी प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्री गणपति शनि राहु केतु देवार्पणमस्तु। अथ श्री विनायक स्तोत्र। देवदेवसुतं देवं जगद्विघ्नविनायकं हस्तिरूपं महाकायं सूर्यकोटिसमप्रभं वामनं जटिलं कान्तं ह्रस्वग्रीवं महोदरं धूम्रसिन्दूरयुद्गण्डं विकटं प्रकटोत्कटम् एकदन्तं प्रलम्बोष्ठं नागयज्ञोपवीतिनं त्र्यक्षं गजमुखं कृष्णं सुकृतं रक्तवाससं दन्तपाणिं च वरदं ब्रह्मण्यं ब्रह्मचारिणं पुण्यं गणपतिं दिव्यं विघ्नराजं नमाम्यहं देवं गणपतिं नाथं विश्वस्याग्रेतुगामिनं देवानामधिकं श्रेष्ठं नायकं सुविनायकं नमामि भगवं देवम् अद्भुतं गणनायकं वक्रतुण्डप्रचण्डाय उग्रतुण्डाय ते नमः चण्डाय गुरुचण्डाय चण्डचण्डाय ते नमः मत्तोन्मत्तप्रमत्ताय नित्यमत्ताय ते नमः उमासुतं नमस्यामि गंगापुत्राय ते नमः ओंकाराय वषट्कार स्वाहाकाराय ते नमः
मंत्रमूर्ते महायोगिन् जातवेदे नमो नमः। परशुपाशकहस्ताय गजहस्ताय ते नमः। मेघाय मेघवर्णाय मेघेश्वर नमो नमः। घोराय घोररूपाय घोरघोराय ते नमः। पुराणपूर्वपूज्याय पुरुषाय नमो नमः। मदोत्कटनमस्तेस्तु नमस्ते चण्डविक्रम। विनायक नमस्तेस्तु नमस्ते भक्तवत्सल। भक्तप्रियाय शान्ताय महातेजस्विने नमः। यज्ञाय यज्ञहोत्रे च यज्ञेशाय नमो नमः। नमस्ते शुक्लभस्मांग शुक्लमालाधराय च मदक्लिन्नकपोलाय गणाधिपतये नमः। रक्तपुष्पप्रियाय च रक्तचन्दनभूषित अग्निहोत्राय शान्ताय अपराजयते नमः। आखुवाहन देवेश एकदन्ताय ते नमः। शूर्पकर्णाय शूराय दीर्घदन्ताय ते नमः। विघ्नं हरतु देवेश शिवपुत्रो विनायकः। जपादस्यैव होमाच्च सन्ध्योपासनस्तथा विप्रो भवति वेदाढ्यः क्षत्रियो विजयी भवेत्। वैश्यो धनसमृद्धः स्यात् शूद्रः पापैः प्रमुच्यते। गर्भिणी जनयेत् पुत्रं कन्या भर्तारमाप्नुयात्। प्रवासी लभते स्थानं बद्धो बन्धात् प्रमुच्यते। इष्टसिद्धिमवाप्नोति पुनात्यासत्तमं कुलं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं सर्वकामप्रदं पुंसां पठतां शृणुतामपि। अथ श्री शनि स्तोत्र। कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः। नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुडान्नोदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्। गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी। एकस्त्रिधारिगयजुः साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः
कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। अथ श्री राहु स्तोत्रम्। शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम् सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजङ्गे षष्तीक्ष्णदंष्ट्रः क्रूरकर्माग्रहाधिपः 12 नामानि नित्यं यो नियतः पठेत् जप्त्वा तु प्रतिमां रम्यां शीर्षजां माशसुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दूर्वाण्याज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावद् अष्टोत्तरं शतं हुत्वैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकम् सर्वापदविनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिनवरदायक गरलातिगरालास्य गदान्मेनाशयाखिलान् स्वरभानो सर्पवदन सुधाकरविमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्नो जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरतिप्रसन्नाः। अथ श्री केतु स्तोत्रम्। मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्यात् गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रम् केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति कुलुक्थ्यधान्ये विलिखित षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखित च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ
केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारी प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्री गणपति शनि राहु केतु देवार्पणमस्तु। अथ श्री विनायक स्तोत्र। देवदेवसुतं देवं जगद्विघ्नविनायकं हस्तिरूपं महाकायं सूर्यकोटिसमप्रभं वामनं जटिलं कान्तं ह्रस्वग्रीवं महोदरं धूम्रसिन्दूरयुद्गण्डं विकटं प्रकटोत्कटम् एकदन्तं प्रलम्बोष्ठं नागयज्ञोपवीतिनं त्र्यक्षं गजमुखं कृष्णं सुकृतं रक्तवाससं दन्तपाणिं च वरदं ब्रह्मण्यं ब्रह्मचारिणं पुण्यं गणपतिं दिव्यं विघ्नराजं नमाम्यहं देवं गणपतिं नाथं विश्वस्याग्रेतुगामिनं देवानामधिकं श्रेष्ठं नायकं सुविनायकं नमामि भगवं देवम् अद्भुतं गणनायकं वक्रतुण्डप्रचण्डाय उग्रतुण्डाय ते नमः चण्डाय गुरुचण्डाय चण्डचण्डाय ते नमः मत्तोन्मत्तप्रमत्ताय नित्यमत्ताय ते नमः उमासुतं नमस्यामि गंगापुत्राय ते नमः ओंकाराय वषट्कार स्वाहाकाराय ते नमः मंत्रमूर्ते महायोगिन् जातवेदे नमो नमः परशुपाशकहस्ताय गजहस्ताय ते नमः मेघाय मेघवर्णाय मेघेश्वर नमो नमः घोराय घोररूपाय घोरघोराय ते नमः पुराणपूर्वपूज्याय पुरुषाय नमो नमः मदोत्कट नमस्तेस्तु नमस्ते चण्डविक्रम विनायक नमस्तेस्तु नमस्ते भक्तवत्सल भक्तप्रियाय शान्ताय महातेजस्विने नमः यज्ञाय यज्ञहोत्रे च यज्ञेशाय नमो नमः नमस्ते शुक्लभस्मांग शुक्लमालाधराय च मदक्लिन्नकपोलाय गणाधिपतये नमः रक्तपुष्पप्रियाय च रक्तचन्दनभूषित अग्निहोत्राय शान्ताय अपराजयते नमः आखुवाहन देवेश एकदन्ताय ते नमः शूर्पकर्णाय शूराय दीर्घदन्ताय ते नमः विघ्नं हरतु देवेश शिवपुत्रो विनायकः जपादस्यैव होमाच्च सन्ध्योपासनस्तथा विप्रो भवति वेदाढ्यः क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः पापैः प्रमुच्यते गर्भिणी जनयेत् पुत्रं कन्या भर्तारमाप्नुयात् प्रवासी लभते स्थानं
बद्धो बन्धात् प्रमुच्यते इष्टसिद्धिमवाप्नोति पुनात्यासत्तमं कुलं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं सर्वकामप्रदं पुंसां पठतां शृणुतामपि। अथ श्री शनि स्तोत्र। कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुडान्नोदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिगयजुः साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। अथ श्री राहु स्तोत्र। शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजङ्गे शस्तीक्ष्णद्रङ्ष्ट्रः क्रूरकर्माग्रहाधिपः। द्वादशैतानि नामानि नित्यं यो नियतः पठेत् जप्त्वा तु प्रतिमां रम्यां शीशजां माशसुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दूर्वाण्याज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावद् अष्टोत्तरं शतं हुत्वैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकम् सर्वापदविनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिनवरदायक
गरलातिगरालास्य गदान्मेनाशयाखिलान् स्वरभानो सर्पवदन सुधाकरविमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्नो जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगाः सुरतिप्रसन्नाः। अथ श्री केतु स्तोत्र। मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमं। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमं गुह्यात् गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति कुलुक्थ्यधान्ये विलिखित षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखित च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारी प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्री गणपति शनि राहु केतु देवार्पणमस्तु।